वाट्साप् ग्रूप् एव अस्माकं it will be the medium of communication. किमपि कक्षा समये परिवर्तनम् अस्ति, एतादृशाः विषयाः वाट्साप् गणे एव भवन्ति। अतः कृपया वाट्साप् गणे प्रविशन्तु। एकः अंशः। द्वितीयः अंशः अस्ति गूगल क्लासरूम। अस्माकं गृहपाठाः गृहकार्यं गूगल क्लासरूम माध्यमेन प्रकाश्यन्ते। तत्र एव गृहपाठान् स्थापयामः, तत्र एव उत्तराणि अपि स्थापयामः। अतः गूगल क्लासरूम इत्यस्य निमित्तं गूगल अकाउंट अपेक्षते। यदि भवतां समीपे गूगल अकाउंट जीमेल अकाउंट नास्ति तर्हि कृपया एकं निर्मीय ततः परं गूगल क्लासरूम मध्ये प्रविशन्तु। अतः प्रथमः विषयः वाट्साप् गणे निश्चयेन प्रविशन्तु। द्वितीयः अंशः अस्ति गूगल क्लासरूम। Google Classroom requires a Google account. Please create a Google account if you don't have one and enter the Google Classroom. द्वितीयः अंशः। अस्तु, इतोपि सन्ति। So there is the location in the Google Drive where the slides will be stored and various other resources. Those will be communicated through the WhatsApp group and the Google group. अस्तु, तर्हि सः एव तृतीयः विषयः अस्ति Google group. Google groups you join using your email. So that sometimes announcements will also be sent out through the Google groups, but for the most part everything will be also on WhatsApp. अतः प्रथमं कृपया कथमपि WhatsApp गणे प्रविशन्तु। अस्तु। For Google group we don't have to do anything, right? You already added us. आम्। So those who have received the invitation for the WhatsApp link, they are already on the Google group. If you have not received, please let me know after the class. Okay. May I know how to contact you if we haven't been successful in doing all this? Aham atra eva bhavishyami. So I will be here after the class is over, and I can tell you how to contact. Oh, okay. अस्तु, इतोपि अस्तु, चत्वारः विषयः अस्ति। अस्माकं किं शैली अस्ति, एषा कक्षा परस्परं वयं सर्वे परस्परं संवादं कृत्वा चर्चां कृत्वा एतां कक्षाम् अग्रे आनयामः। So this is a very interactive class. अतः कृपया सर्वे वीडियो ऑन कुर्वन्तु। ये न कृतवन्तः कृपया वीडियो अपि ऑन कुर्वन्तु, because this will be an interactive class. अस्तु। Just excuse me, just give me a little time to connect the camera. I'm a little zero in technology. अस्तु, so maybe next week, maybe the week after, I'll connect the camera. Okay. अस्तु, चिन्ता नास्ति। यथा शक्यं कुर्वन्तु। निश्चयेन कर्तुं न शक्नुवन्ति चेत् चिन्ता नास्ति। अस्तु, वयं अस्तु, केचन नूतनाः छात्राः अत्र सन्ति ये ओरिएंटेशन सेशन सत्रं न आगतवन्तः। अतः पुनः एकवारं अस्माकं लघुपरिचयं कुर्मः। इत्युक्ते नाम, अस्माकं नाम किं, कुत्र वसामः, तावदेव पर्याप्तम्।
अस्तु अहम् आरम्भं करोमि मम नाम हयवर्धः अहं कैलिफोर्निया प्रदेशे सांता क्लारा नगरे वसामि अस्तु अग्रे भाग्या महोदय भवती सर्वेभ्यः नमस्कारः मम नाम भाग्या अहम् ओहायो राष्ट्रे कोलंबस नगरे वसामि अस्तु धन्यवादः वेङ्कटरामन् महोदय भवान् भवतः ध्वनिः म्यूट् मध्ये मम नाम वेङ्कटरामन् अहं भारतदेशे चेन्नैनगरे वसामि अस्तु उत्तमं हेमा महोदय मम नाम हेमा शङ्कर मुम्बै मध्ये वसति अधुना सियाटिल् नगरे आगतवती सियाटिल् नगरे अस्तु उत्तमं बहु उत्तमं जनेव जी भवान् कृपया वदतु अहं जनेवः लास् एञ्जलस् नगरे वसामि बहु सन्तोषः अस्तु उत्तमं अग्रे माया महोदय मम नाम माया अहं दुबै नगरे वसामि अस्तु उत्तमं मोहिनी जी मम नाम मोहिनी अहम् अमेरिका देशे ओहायो राष्ट्रे कोलंबस नगरे वसामि अस्तु धन्यवादः परमेश्वरन् वर्य कृपया वदतु नमः सर्वेभ्यः मम नाम परमेश्वरः अहं भारतदेशे मुम्बै नगरे वसामि अस्तु उत्तमम् अग्रे प्रिया महोदय भवती वदति वा नमस्ते महोदय क्षम्यताम् मम नाम प्रिया अहं USA देशे वसामि न्यू जर्सी नगरे वसामि अस्तु उत्तमम् उत्तमम् अस्तु राम महोदय भवान् कृपया वदतु मम नाम रामः अहं कैलिफोर्निया प्रदेशे फ्रीमोंट नगरे वसामि अस्तु उत्तमं सजीव जी नमः सर्वेभ्यः मम नाम सजीवः अमेरिका देशे ओहायो राज्ये कोलंबस नगरे वसामि अस्तु उत्तमं शारदा महोदय मम नाम शारदा मदुरै नगरात् इदानीं फिनिक्स् नगरम् आगतवती फिनिक्स् नगरे वसामि अस्तु उत्तमं उमा महोदय भवती वदति वा उमा मीनाक्षी अत्र अहं बॉम्बे नगरे वसामि भारतदेशे अस्तु बहु उत्तमं शैलजा महोदय नमस्ते मम नाम शङ्करी शैलजापि अहं कैलिफोर्निया राज्ये सैन् रमोन् नगरे वसामि अस्तु बहु उत्तमं भवती कावेरी शिबिरम् आगतवती किल गतवर्षे आम् गतवर्षे न गतवर्षे आमाम् आम् 2019 आमाम् उत्तमं स्वागतं भवान् अपि आगतवान् तत्र आम् आम् अहमपि भवत्याः कक्षायाम् आसम् तत्र मेधा इति कक्षा आसीत् किल आम् अस्तु स्वागतम् अपि च अनुराधा महोदय भवती वदति वा यस् सर् अहम् अनुराधा चेन्नै नगरे वसामि that's all तावत् पर्याप्तम् अस्तु धन्यवादः धन्यवादः वयम् इदानीं पाठे प्रविशामः
पाठे वयं प्रविशामः। यथा गतकक्षायाम् उक्तं, एषा कक्षा एतस्याः कक्षायाः उद्देशः अस्ति एकः अस्ति शिक्षा इति संस्कृतभारत्याः तृतीयस्तरीय परीक्षा अस्ति। तां कक्षायां अथवा तदर्थं पाठान् पठिष्यामः। सः एकः अंशः। परन्तु मुख्यः अंशः अस्ति, वयं इतः पूर्वं परिचयः प्रवेशः इति परीक्षाद्वयम् आसीत्। तत्र वयं बहून् विषयान् ज्ञातवन्तः। एतस्मिन् स्तरे वयं तान् विषयान् इतोपि दीर्घतया गम्भीरतया पठामः, अपि च तेषां प्रयोगः कथं करणीयः इत्यपि जानीमः। भाषणे अथवा लेखने कथं कुर्मः इति जानीमः। अतः practical application is the main focus of this level. अस्तु, तद् एकः प्रश्नः अस्ति। कृपया पृच्छतु। अहं परीक्षा अपि च प्रवेशः एक्साम् न दत्तवती। कोऽपि प्राब्लम् अस्ति वा? न, संशयः नास्ति। अत्र परीक्षा लेखनीया इति नियमः इति सर्वं नास्ति। परन्तु यदि भवती एतस्मात् स्तरात् अनन्तरं शिक्षा परीक्षां लेखितुम् इच्छति चेत् तर्हि प्रथमं प्रवेशः अपि च परिचयः इति परीक्षाद्वयं लेखनीयमेव। अतः in the next 6 months or so there will be a few opportunities to write the Pravesha Parichaya exam for those who have not taken it before. Tad agre vadishyami. चिन्ता नास्ति। एकपि प्रश्नः अस्ति। अहं संस्कृतभारती वेब्सैट् मध्ये दृष्टवती, तत्र इंग्लिश मीडियम पुस्तकं हिंदी मीडियम पुस्तकं सर्वे भिन्नः अस्ति। किं पुस्तकं out of stock अपि अस्ति। out of stock अस्ति। आम् English medium is quite good as far as I know. अतः तदेव भवन्तः क्रीणन्तु। I know there are some difficulties obtaining the books now. You can contact your local Samskrita Bharati center and they will tell you how to get the books. One second. So I've also not done the previous courses. So all the course books will be available here in Seattle Samskrita Bharati? Seattle Samskrita Bharati, I think the main Pustakalaya for Samskrita Bharati is in San Jose and in New York. I believe the books are actually currently maybe out of stock. But you can go online and request. Even if it is out of stock, I think they'll mail it to you once it is available. You can contact them. The Seattle Center? Seattle Center. एतदेव पुस्तकं शिक्षा इति पुस्तकम् अस्ति। एतदेव भवद्भिः क्रेतव्यम्। The previous books also I have to buy, isn't it? Because I need to give the exam. अस्तु अस्तु। तर्हि परिचयः इति पुस्तकम् अस्ति, प्रवेशः इति अस्ति। So how many books? The whole set I can buy if available. If available you can buy, but at the least it is recommended you have the first 3 books. Pravesha, Parichayah, अपि च शिक्षा. ठीक, धन्यवादः। अस्तु, उत्तमम्।
पाठं प्रविशामः। अस्तु, प्रथमं श्वः अथवा परश्वः अस्ति दीपावलिः अथवा दीपावली। दीपावलिपर्वणः सर्वेभ्यो शुभाशयाः। तदर्थं दीपावलेः एकः वैशिष्ट्यम् अस्ति यत् तस्मिन्नेव दिने रामः रावणं जितवान् इति वैशिष्ट्यम् अस्ति तस्य दिनस्य। अतः वयं किं कुर्मः, अद्य प्रथमम् आदौ रामायणम् इति कामिक् रूपेण इदानीम् आगतम् अस्ति। रामायणम् इति कामिक् रूपेण आगतम् अस्ति। प्रायः केचन भवन्तः जानीयुः। अहम् इदानीं शेर् करोमि। अस्तु अस्तु, अत्र अस्ति। अहम् अग्रे लिङ्क्स् इति सर्वं प्रेषयामि। परन्तु वयं किं कुर्मः, प्रत्येकं कक्षायां पुटद्वयं पठामः। We will read 2 pages of the Ramayanam in each class. एतेन अस्माकं ज्ञानं कुत्र अस्ति, के पाठाः पुनः पुनरवलोकनीयाः इति सर्वं वयं जानीमः। अतः एतेन वयं प्रारम्भं कुर्मः। एकनिमिषम्। इदानीं दृश्यते वा मम सङ्गणकं? अस्तु, रामायणं कः पठितुम् इच्छति? अस्माकं क्रमः अस्ति, परन्तु इदानीं कोऽपि पठितुं शक्नोति। अतः कृपया कोऽपि पठतु। अस्तु, भाग्या महोदय, भवती प्रारम्भं करोतु। एतद् अत्र वाक्यद्वयं पठतु। प्राचीनभारते कोशलः इति राज्ञा दशरथेन शासित एकं समृद्धं राज्यम् आसीत्। सरयूनदी तटस्थस्य कोशलस्य राजधानी अयोध्या आसीत्। अस्तु, अत्र यथा वयं पठामः तथा पूर्व पठितान् अंशान् पुनरवलोकनं कुर्मः। प्रायः वयं सर्वे एतत् वाक्ये के प्रयोगाः सन्ति इति जानीमः, परन्तु न जानीमः चेत् कृपया वदन्तु। तान् पाठान् पुनरभ्यासं कुर्मः। पुनरभ्यासं कृत्वा नूतनान् पाठान् गच्छामः। अत्र अहं कांश्चन प्रश्नान् पृच्छामि। प्रथमं प्राचीनभारते कोशलः इति राज्ञा दशरथेन शासितम् एकं समृद्धं राज्यम् आसीत्। अस्मिन् वाक्ये राज्ञा दशरथेन इति कः प्रयोगः? तृतीया विभक्ति। तृतीया विभक्ति। राजा दशरथः राज्ञा दशरथेन। किमर्थं राजन् शब्दः? किं? राजन् प्रातिपदिकं। राजन् शब्दः। तद् सत्यम्। आम्। किमर्थम् अत्र तृतीया विभक्तिः अस्ति? दशरथेन शासितं। केन शासितं? राज्ञा दशरथेन। अत्र कर्मणि प्रयोगम् उपयोगं कृतम् अस्ति महोदय। अत्र कर्मणि प्रयोगम् उपयोगं कृतम् अस्ति। कर्मणि प्रयोगः। आम्, उत्तमम्। शासितम् इत्युक्ते किं? शासितं
शासितम् इत्युक्ते किं भवन्तः वदन्ति वा? It is ruled by past Palanam. participle. पालनं विराजितं निर्मितं नास्ति शासितम् इत्युक्ते रूल्ड् बै राजितं यथा राज्ञपालनम् इति शङ्करी महोदय तथा पालनं शासनं अस्तु अत्र कर्मणि प्रयोगः अस्ति अत्र शासितम् एकं समृद्धं राज्यम् आसीत् अत्र किमर्थं सर्वं एवं भवति किमर्थं शब्दाः अम् इत्यनेन समाप्यन्ते किमर्थं शासितः एकः समृद्धः राज्यं तथा नास्ति किमर्थम् एकं समृद्धं राज्यम् अस्ति कर्मणि participle अस्तु अहम् एतस्य शब्दस्य विषये एव न पृच्छामि अत्र आहत्य चत्वारः शब्दाः सन्ति ते सर्वे अम् इत्यनेन एव समाप्यन्ते शासितम् एकं समृद्धं राज्यं किमर्थं नपुंसकलिङ्गमस्ति अपि च विशेषण विशेष्यभावः अत्र राज्यम् इति विशेष्यम् अस्ति नौन् अब्जेक्टिव् नौन् नपुंसकलिङ्गम् अस्ति परन्तु राज्यम् इति नौन् अस्ति शासितम् is describing rajyam ekam describing rajyam samriddham describing rajyam अतः विशेषणानि पदानि ते सर्वे तानि सर्वे अस्तु अग्रे गच्छामः कः पठितुम् इच्छति द्वितीयं वाक्यम् अहम् अस्तु हेमा महोदय भवती पठतु इदानीं तिस्रः राज्ञः सन्नपि राजा दशरथस्य एकोऽपि पुत्रः न जातः अतः पुत्रलाभार्थं राजा एकं यज्ञं कृतवान् प्रज्वलतः पर्याप्तम् अत्र प्रश्नः अस्ति कृतवान् इति अस्ति अतः पुत्रलाभार्थं राजा एकं यज्ञं कृतवान् इति किं तस्य कः अर्थः किं दर्शयति अस्तु तवतु प्रत्ययः भूतकालं दर्शयति भवन्तः प्रत्ययाः यानां नामानि न जानन्ति चेत् चिन्ता नास्ति एतत् सर्वं पुनः अवलोकनं कुर्मः परन्तु भूतकालं दर्शयति कृतवान् इति भूतकालं दर्शयति पुत्रलाभार्थं राजा एकं यज्ञं कृतवान् अस्तु उत्तमम् अग्रे गच्छामः माया महोदय भवती पठति वा किञ्चित् अनिष्टः ध्वनिः कृपया मा भवतु कृपया म्यूट् कुर्वन्तु प्रज्वलत यागाग्ने पात्रहस्त दिव्यपुरुषः आविर्भूत्वा राजानम् अवदत् देवैः एकनिमिषं कुत्रापि ध्वनिः आगच्छति अहं किं करोमि सर्वेषां म्यूट् करोमि अस्तु माया महोदय भवती एव अन्म्यूट् कृत्वा कृपया पठतु प्रज्वलत यागाग्ने
पात्रहस्तः दिव्यपुरुषः आविर्भूत्वा राजानम् अवदत्। देवैः एकनिमिषं। प्रज्वलतः यागाग्नेः पात्रहस्तः दिव्यपुरुषः। अत्र प्रज्वलतः इति किं कः प्रयोगः? तप्रत्यय न न न तप्रत्ययः नास्ति। शत्रुप्रत्ययः। शत्रुप्रत्ययः वा? शत्रु न। प्रज्वलन् प्रज्वलत् इति प्रातिपदिकं। प्रज्वलतः यागाग्नेः। अस्तु प्रज्वलन् सः प्रज्वलन् पञ्चमी विभक्ति। अस्तु एतत् प्रयोगः एषः प्रयोगः यथा शङ्करी महोदया उक्तवती शत्रुप्रत्ययः एतदेव वयम् एतस्मिन् स्तरे पठामः अतः चिन्ता नास्ति। अस्तु अग्रे कृपया पठतु माया महोदय। देवैः प्रेषितम् एतत् पायसं पत्नीभ्यः देहि यस्य भोजनेन तासां पुत्राः भविष्यन्ति। अत्र अनन्तरं सः दिव्यपुरुषः अदृश्य अभवत्। अस्तु अत्र प्रश्नाः सन्ति वा? स्पष्टमेव किल? अहं पठामि न? कः पठितुमिच्छति? शारदा महोदय। अहम् अग्रे। अस्तु पठतु। अग्रे न दृष्टवन्तः। अग्रे पठतु। अग्रे तदमूल्य वरप्रसादः गृहीत्वा सन्तुष्टः राजा ज्येष्ठराज्ञी कौशल्याम् अवदत्, प्रिये कौशल्ये एतस्य अर्थभागं स्वीकरोतु येन भवत्या पुत्रः प्रजायते। अत्र तद् अमूल्यं वरप्रसादं गृहीत्वा इति कः प्रत्ययः? त्वा प्रत्ययः। वयं सर्वे जानीमः। सन्तुष्टः राजा अत्र मुद्रणदोषः ज्येष्ठराज्ञी इति भवति। ज्येष्ठराज्ञी अत्र ज्येष्ठराज्ञीम् इति भवेत्। ज्येष्ठराज्ञीं कौशल्याम् अवदत्। अस्तु अत्र प्रजायते इति अस्ति। तत् किम्? आत्मनेपदे वा? जायन्ते। आम् आम् अस्तु परमेश्वर महोदय भवान् वदतु। उपसर्गः अस्ति प्रजायते इति आत्मनेपदी प्रा इति उपसर्गः। जायते इति आत्मनेपदी क्रियारूपं प्र इति योजयित्वा प्रजायते इति भवति। उत्तमम् उत्तमं। प्रजायते इति रूपं सिद्धं भवति। अस्तु धन्यवादः। इदानीं अनुराधा महोदय भवती एतत् पठति वा अग्रे? कौशल्ये एतस्य अर्धभागं स्वीकरोतु। Sir, I am joining from phone. I am not able to see the letters. Sorry, from next class I'll join in computer and read. अस्तु अस्तु चिन्ता नास्ति। प्रिया महोदय भवती पठितुम् इच्छति वा एतत्? अस्तु। अनन्तरं शेषं पायसं विभज्य अन्याभ्यां पत्नीभ्यां सुमित्रा कैकेयीभ्याम् अयच्छत्। यथा काले तस्य 4 पुत्राः अजायन्त। कौशल्यायाः पुत्रः रामः, कैकेय्याः भरतः, सुमित्रायाः च लक्ष्मणशत्रुघ्नौ। अस्तु अत्र किमर्थं
सुमित्रायाः च लक्ष्मणशत्रुघ्नौ अत्र कौशल्यायाः एकः एव पुत्रः आसीत् रामः कैकेय्याः अपि एकः एव पुत्रः भरतः परन्तु सुमित्रायाः पुत्रद्वयम् अजायत किमर्थम् प्रिया महोदया एव वदतु द्वौ पुत्रौ कौशल्या कैकेयी अर्धभागं अर्थभागं कैकेयी स्वीकृतवती अत्र एव अत्र दत्तमस्ति प्रिये कौशल्ये एतस्य अर्धभागं स्वीकरोतु इति उक्त्वा राजा दशरथः कौशल्याम् अर्धभागं कौशल्याम् अर्धभागं दत्तवान् वा न अहं कौशल्यां कैकेय्यामपि अर्धभागं दत्तवान् ततः कौशल्या कैकेयी तस्याः भागस्य अर्धभागं सुमित्रा half to Kaushalya and the rest to all. तदेव अहमपि चिन्तितवान् I thought he gives half to Kausalya and half to Kaikeyi and they both give half of theirs to Sumitra, right? No? एवं वा अहं न सम्यक् न जानामि कोऽपि जानाति चेत् कृपया वदतु I will refer and tell. अस्तु अस्तु परन्तु आम् तदर्थं सुमित्रा एव इतोपि पायसं पीतवती अतः तस्याः पुत्रद्वयम् अजायत इति अस्तु अग्रे कः न जनेव महोदय भवान् कृपया पठतु अस्तु राजकुमाराः वेदान् अधीतवन्तः ते अश्वगजचालनं विदितवन्तः अस्तु 16 वर्ष एकनिमिषं राजकुमाराः वेदान् अधीतवन्तः वेदान् इति का विभक्तिः भवान् एव वदतु द्वितीय विभक्ति बहुवचनम् अस्तु उत्तमं द्वितीय विभक्ति बहुवचनम् अत्र ते अश्वगजचालनं विदितवन्तः विदितवन्तः इत्यस्य कः अर्थः विद्वान् अभवत् अस्तु अस्तु तस्य धातुः कः इति कोऽपि जानाति वा विद् विद् इति धातुः तस्य लट् लकार प्रथमपुरुष रूपं कोऽपि वदति वा विद्वान् विद्वानौ विद्वन् एतस्य नास्ति लकार लट् लकार विद् इति धातोः क्रियापदरूपं पृच्छामि लट् लकारे विद्यते विद्येते विद्यन्ते न न न सः अपि वदतु दीयते न न इदानीमेव कोऽपि सम्यक् वेत्ति विदतुः विदन्ति वेत्ति अन्यः अपि अन्यत् अपि रूपम् अस्ति वेद इति परन्तु वेत्ति इति लट्लकार प्रथमपुरुष एकवचनरूपम् अस्ति विशेषपदम् अस्ति अस्तु अत्र वस्तुतः एषः शब्दः अन्यासां भाषाणामपि प्रयुक्तः अस्ति विद् आङ्ग्लभाषायां वीडियो इति वदामः किल तत्रापि विद् इति धातोः एव आगच्छति सः शब्दः अस्तु वेदः अपि तत्र एव वेदः अपि अस्तु भवतीं कथम् अहं
आह्वयामि शैलजापि सम्यक् एव। अस्तु अहं शङ्करी शैलजा अस्तु शैलजा महोदय कृपया अन्तिमं वाक्यं पठतु। 16 वर्षात् पूर्वं ते शास्त्रप्रयोगे निपुणाः अभवन्। के शास्त्रप्रयोगे निपुणाः अभवन्? 4 पुत्राः। अस्तु उत्तमम्। 16 वर्षात् पूर्वं एषः प्रयोगः सम्यक् वा? पञ्चमी सम्यक्। आम्। कथं? पूर्वस्य उपपदविभक्ति पञ्चमी विभक्ति एव प्रयोगं करणीयम्। पूर्वं परं पूर्वं वा परं वा? द्वयोः अपि। द्वे अपि। आम् आम् परन्तु अत्र अनर्थः भवति। दिस् डस् नाट् सीम् टु मेक् सेन्स् टु मी। प्रथमं किमर्थम् अत्र एकवचनम् अस्ति? 16 वर्षेभ्यः पूर्वम् इति भवेत् किल? 16 वर्षेभ्यः पूर्वम् इति। अस्तु किमर्थं पूर्वं? 16 वर्षेभ्यः पूर्वं कस्मात् पूर्वम्? इदानीं वयं परमेव साधु किल? अत्र ते न तेषां वयसि 16 वर्षात् पूर्वं। ओ तेषां वयसि। अस्तु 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 तर्हि 16 वर्षात् पूर्वम् इति सम्यक् एव इति चिन्तयामि। अस्तु अस्तु 16 वर्षात् पूर्वं ते शस्त्रप्रयोगे निपुणाः अभवन्। शस्त्रप्रयोगे शस्त्रः इत्युक्ते किम्? अस्त्रः शस्त्रः भेदः अस्ति। शस्त्रः मन्त्रद्वारा प्रयोगं करोति। अस्त्रमन्त्रद्वारा। ओके सारी वैस् वर्सा। अस्तु बहु उत्तमं बहु उत्तमम्। अस्तु अत्र ये पूर्वमेव इदानीं शैलजा महोदया पूर्वं शत्रुप्रत्ययः इति उक्तवती। सा प्रायः तत् जानाति। अतः ताम् एतं प्रश्नं पृच्छामि। अत्र प्रथमे पृष्ठे तिस्रः राज्ञः सन्नपि एषः प्रयोगः उचितः वा अथवा एतत् वाक्यम् उचितं वा इति भवती वदतु। आम् उचितम्। उचितं वा? आम्। सन्नपि सः पत्नीकः राजा तिस्रः पत्नीकः तथापि तस्य सः पुत्रविहीनः अस्ति। अस्तु बहु उत्तमं बहु उत्तमम्। अस्तु इदानीं वयं पुटद्वयं पठितवन्तः। अत्र प्रश्नाः सन्ति वा अथवा कमपि विषयं भवन्तः न जानन्ति इतोपि पुनरवलोकनं करणीयम् इति चिन्तयन्ति वा? Astu. Sir, I did not understand that Vayasi and Purvam, that I did not understand. Atra. Why Param is not used? I did not understand. Why what is not used? Param. Why Purvam is used and why Param is not used? Kopi vaktum ichchati va? So Kopi. Before they they became expert before they attained age of 16. 16. Sorry, 16. Before the age of 16. Before the age of 16. And okay. Yeah, okay. Now I understand. Okay. And why it is in Ekavachanam? Can you please tell me? Tatra mama api
संशयः अस्ति एकं वयः एव भवति किल each one okay thank you so much age of 16 अस्तु बहु उत्तमम् अग्रे गच्छामः अहम् इदानीम् एकम् अंशं दर्शयामि विशेषणविशेष्यभावः इति पूर्वं वयं दृष्टवन्तः एव अत्र कामिक् मध्ये अपि विशेषणविशेष्यभावः आसीत् अत्र शासितम् एकं समृद्धं राज्यम् अत्र आसीत् बहुत्र आसीत् प्रज्वलतः यागाग्नेः तत्र एकः प्रश्नः शासितं किं प्रयोगम् अहं न पठितवान् शत्रुप्रयोगं शानच् प्रयोगम् अत्र अस्तु कोऽपि वदति वा कोऽपि वक्तुं शक्नोति वा न वयं पूर्वं वयं शत्रु शानच् इति रूपाणि न पठितवन्तः अत्र शत्रु शानच् नास्ति अन्यः प्रत्ययः अस्ति अहं चिन्तयामि क प्रत्ययः इति आम् आम् सम्यक् ख वा अहं तं प्रत्ययं न जानामि किम् अस्ति ख इति एकः प्रत्ययः अस्ति वा अस्ति तादृशमपि अस्ति क्त अथवा ख इति अहं चिन्तयामि अस्तु अस्तु द्वितीय न यथा सः यथा भवान् लिखितवान् तादृशम् अस्तु अस्तु क अस्तु प्रथमस्थम् अहम् एतं प्रत्ययं न जानामि परन्तु रूपसाम्यम् अस्ति वा इक्त क इत्यनयोः अस्तु क्त प्रत्ययः एव प्रायः नो चेत् क अस्तु उत्तमम् इदानीम् अत्र इक्त प्रत्ययस्य रूपाणि पश्यामः पट् पठितः पठिता पठितं तथा भवति अत्र शासितः शासिता शासितम् इति रूपाणि भवन्ति भूतकालं दर्शयति एतस्य विवरणम् अग्रे पुनः पश्यामः कुत्र वयम् एतस्य प्रयोगं कुर्मः इति अग्रे पश्यामः नाम किं ता प्रत्ययं वा का प्रत्ययं वा इदानीं ता इति स्वीकुर्मः अत्र क्ता इति सम्यक् एव अस्तु अत्र एकनिमिषं भवान् किञ्चित् पुनरवलोकनं कर्तुं शक्नोति वा प्रत्ययः past tense रूपे generally we use it for past tense right in कर्मणि प्रयोग आम् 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 सत्यं तस्य विषये पुनः वयं निश्चयेन पश्यामः द्रक्ष्यामः अग्रे अग्रे पुनः पश्यामः इदानीम् अहम् एकं प्रष्टुम् इच्छामि अत्र उमा मीनाक्षी महोदय भवती एतत् द्रष्टुं शक्नोति वा न महोदय बहु लघु अस्ति बहु लघु अस्ति अहमपि एकनिमिषम् अहं फुल् स्क्रीन् कृत्वा इदानीं किञ्चित् बृहत् अस्ति वा किञ्चित् बृहत् अस्ति नी तदनन्तरं किम् अस्ति न इदानीं सम्यक् अस्ति कंप्यूटर् मध्ये सम्यक् अस्ति भवती भवती फोन् मध्ये अस्ति वा
भवती फोन मध्ये अस्ति न चेत् न न अहं कंप्यूटर् मध्ये अस्मि आमां कंप्यूटर् मध्ये अपि किञ्चित् लघु एव अस्ति परन्तु अहं इतोपि बृहत् करोमि अग्रे इदानीं न परन्तु क्लारिटी नास्ति बृहत् करोति चेत् इट् बिकम्स् वेरी डिस्पर्स्ड् आम् आम् सत्यं सत्यं सम्यक् दृश्यते सम्यक् दृश्यते सम्यक् दृश्यते अस्तु उमा महोदय अहं पुनः भवत्याः समीपं गच्छामि अत्र राम महोदय भवान् द्रष्टुं शक्नोति किल अहं द्रष्टुं शक्नोमि अस्तु कृपया पठतु नीलः घटः रक्तः घटः पीतः घटः पुंलिङ्गरूपम् अस्ति स्त्रीलिङ्गे नीला शाटिका रक्ता शाटिका पीता शाटिका नपुंसकलिङ्गे नीलं पत्रं रक्तं पत्रं पीतं पत्रम् अस्तु उत्तमम् अत्र वयं पश्यामः चेत् विशेष्यम् अत्र अस्ति तदनुसृत्य विशेषणस्य रूपमपि आगच्छति नीलं पत्रं परन्तु नीलः घटः नीला शाटिका इति एतद् वयं जानीमः विशेषण विशेष्य समन्वयः the correlation the matching between the adjective and the noun एतद् वयं जानीमः इदानीम् अत्र विशेषणं किं विशेष्यं किम् इति वक्तव्यम् अस्ति भाग्या महोदय भवती वाक्यत्रयं करोतु स्वच्छं गृहं इत्यत्र गृहं विशेष्यं स्वच्छं विशेषणम् अस्तु उत्तमम् अग्रे दीर्घः बाहुः बाहुः विशेष्यं दीर्घः विशेषणम् रक्तं वस्त्रं वस्त्रं नपुंसकलिङ्गं पदमस्ति विशेष्यं रक्तं विशेषणम् अस्तु उत्तमम् अग्रे अहं करोमि एकनिमिषं शारदा महोदय वेङ्कटरामन् महोदयस्य क्रमः न अभवत् भवान् इतोपि वाक्यत्रयं करोतु कृपया लम्बः कर्णः लम्बः विशेषणं कर्णः विशेष्यम् उन्नतं कक्ष वक्षस्थलम् उन्नतं विशेषणं वक्षस्थलनं स्त्रीलिङ्गं विशेष्यं निपुणः अध्यापकः निपुणः विशेषणम् अध्यापकः विशेषणम् अस्तु उत्तमम् अनुराधा महोदय भवती एतत् द्रष्टुं शक्नोति वा अथवा बहु लघु अस्ति वा द्रष्टुं शक्नोमि सर् अस्तु कृपया अवशिष्टानि वाक्यानि करोति वा पुरातनी पत्रिका पुरातनी विशेषणं पत्रिका विशेष्यं कोमलं पत्रं कोमलं विशेषणं पत्रं विशेष्यं महान् श्रमः महान् विशेषणं श्रमः विशेष्यं बुद्धिमान् मन्त्री बुद्धिमान् विशेषणं मन्त्री विशेष्यम् अस्तु बहु उत्तमम् उत्तमं भवन्तः सर्वे जानन्ति अत्र विशेषणं विशेष्यम् इति अत्र प्रश्नाः सन्ति वा कस्यापि शब्दस्य अर्थं न जानन्ति अथवा किमपि अस्ति चेत् कृपया पृच्छन्तु सो महान् महता महत् खलु आम् महान् महती महती महत् बुद्धिमान् तथा एव बुद्धिमान् बुद्धिमती बुद्धिमत् आम् आम् बुद्धिमत् मित्रं बुद्धिमती महिला इति अस्तु एषा अस्ति कारिका कारिका is a type of shloka that helps us remember
रूल्स् इति चिन्तयामः। एकनिमिषं, कः अत्र पठति? तस्य क्रमः न अभवत्। अस्तु, उमा महोदय, भवती एतत् पठति वा? आम्। यल्लिङ्गं यद्वचनं या च विभक्तिर्विशेष्यस्य तल्लिङ्गं तद्वचनं सैव विभक्तिर्विशेषणस्य इति। अस्तु, भेदाः सन्ति, पाठभेदाः सन्ति, कुत्रापि वयं न, अहं तु अन्यरीत्या पठितवती। भवती वदतु, यत् भवती पठितवती तत् कृपया। यल्लिङ्गं यद्वचनं या च विभक्तिः विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य अपि। विशेषणस्य अपि, उत्तमम् उत्तमम्। परन्तु अर्थः समानः एव। अर्थः समानः। अत्र अस्तु, अहम् एकं प्रश्नं करोमि। विशेषणस्य रूपं विशेष्यम् अनुसरति वा अथवा विशेष्यस्य रूपं विशेषणम् अनुसरति वा? विशेषस्य रूपं विशेषणम् अनुसरति। विशेष्यस्य यत् रूपम् अस्ति तत् रूपं विशेषणस्य अपि अस्ति। The adjective follows the form of the noun. Form इत्युक्ते किं? यत् लिङ्गं, यत् वचनं, या विभक्तिः इति। विभक्ति, वचन, लिङ्ग इति त्रयः अंशाः। एतदपि वयं जानीमः, पूर्वं ज्ञातवन्तः, यल्लिङ्गं यत् वचनं या च विभक्तिः इति। इदानीम् अग्रे गच्छामः। एतद् तु वयं प्रायः पूर्वमेव दृष्टवन्तः। अस्तु, इतोपि अभ्यासाः सन्ति, तद् पुनः कुर्मः अग्रे। अहम् एकं प्रश्नं प्रष्टुम् इच्छामि। अस्तु, अहम् एकं प्रश्नं प्रष्टुम् इच्छामि। इदानीं वाक्यद्वयम् अहम् अत्र लिखामि। बालकः पुस्तकम् अपठत्। बालकः पुस्तकं पठितवान्। अत्र वाक्यद्वयम् अस्ति। अनयोः वाक्ययोः कः भेदः? भवन्तः किं चिन्तयन्ति? अत्र बहवः भेदाः भवितुम् अर्हन्ति। भवन्तः किं चिन्तयन्ति इति वदन्तु। कृपया कोऽपि आरम्भं करोतु। कः भेदः? What is the difference between these two sentences? बालकपुस्तकं लिङ्लकारे अस्ति। लङ्लकारे अस्ति प्रथमवाक्यं। द्वितीयवाक्यं तवतु प्रत्यय। अनुस्वार नियम अपि अस्ति। पुस्तकम् अपठत्। अनुस्वारसन्धिः अस्ति। अनुस्वारसन्धिः अस्ति। आम् आम्, तत् सम्यक्। परन्तु मम अवधानम् अत्र एव अपठत् पठितवान्, तयोः भेदः कः इति। अपठत् वर्ब् अस्ति, पठितवान् नौन् अस्ति। अपठत् इति क्रियापदम्। अत्र नामपदं पठितवान्। अस्तु, नामपदम् इति वदामः, पर चिन्ता नास्ति। नामपदं किम् इति न जानन्ति चेदपि चिन्तां मा कुर्वन्तु, वयं तदपि अग्रे पश्यामः। परन्तु क्रिया इत्युक्ते वर्ब्, परन्तु अत्र वर्ब् नास्ति। अपरः वदतु। कृदन्तरूपम्। कृदन्तरूपम्, उत्तमम् उत्तमम्। तवतु इति
कृदन्तप्रत्ययः अस्ति। आम्, तद् साधु। अन्यः अपरः भेदः अस्ति वा? द्वितीये वाक्ये पदम् इति न वक्तुं शक्नुमः, अतः वयं क्रियापदं योजयामः, अध्याहारं कर्तुं शक्नुमः। अस्ति, आसीत्, तादृशं किमपि वदनीयं तत्र। बहु सम्यक्। अस्ति अथवा आसीत् इति क्रियाशब्दः अथवा क्रियापदम् अध्याहर्तव्यम्। इट् हास् टु बि इन्फर्ड। उत्तमं, बहु उत्तमम्। अन्यः किमपि कोऽपि भेदः अस्ति वा? प्रथमवाक्ये लिङ्गं बालकः दृष्टुं चेत् अहं जानीमः तत्तो पुल्लिङ्ग शब्दः। द्वितीयवाक्ये पठितवान् केवलं पुल्लिङ्गशब्दः अपि बहु उत्तमं, बहु उत्तमम्। अत्र बालकः पुस्तकम् अपठत्, बालिका किं भवति? पुस्तकम् अपठत् एव वा? अत्र भेदः नास्ति वा? आम्, भेदः नास्ति, अपठत् एव। परन्तु अत्र किं भवति? पठितवती, बालिका पठितवती। बालिका पुस्तकं पठितवती, पठितवती अस्ति, आसीत् इति। किमर्थम् एवं? किमर्थम् एवं? बालिका पठितवती परन्तु बालकः पठितवान्, किमर्थम्? तत्र विशेषणं बहु उत्तमं, बहु उत्तमम्। अत्र विशेषणविशेष्यभावः अस्ति, यत् वयं पूर्वं दृष्टवन्तः। अत्र पुरातनं भवनं तथा अत्र विशेषणविशेष्य समन्वयः दृश्यते। कः किं विशेषणं, कः विशेष्य शब्दः? बालिका विशेषणं, विशेष्यं, बालिका इति विशेष्यं, विशेष्यं। सम्यक् वा? पठितवती विशेषणं, पठितवती विशेषणं, पठितवती विशेषणम्। अस्तु, अत्र अवधानं भवतु। दिस् इस् अ वेरी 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 important concept to understand, that underlies the pratyayas that we will learn at this level also. एतस्मिन् स्तरे अपि वयम् इतोपि प्रत्ययान् पठामः, परन्तु this is the underlying concept. Please understand, अत्र विशेषण विशेष्य भावः अस्ति। बालिका इति विशेष्यं, पठितवती इति विशेषणम् अस्ति। अस्तु, तर्हि अहम् इदानीम् अस्तु, वाक्यद्वयं वदामि। अस्तु, वाक्यद्वयं लिखामि। बालकः पुस्तकं अस्तु, प्रश्नः अस्ति। अत्र अपठत् इति अस्ति, अत्र पठितवान् इति अस्ति। किमर्थं रूपद्वयं भवति? किमर्थं वयम् अपठत् इत्येव सर्वत्र उपयोगं न कुर्मः? किमर्थम् अन्यत् रूपम् अस्ति? पठितवान्, पठितवती इति कुत्र वयम् उपयोगं कुर्मः यत्र अपठत् इति उपयोगं कर्तुं न शक्नुमः? एषा भाषा कीर्तिः अस्ति, बहूनि time difference. I think there is time difference, apatat and patitavan. अस्तु, न यत् प्रिया महोदया उक्तवती, एकस्यां भाषायाम् एकं विषयं वक्तुं बहवः मार्गाः भवेयुः। There may be many ways of expressing the same. तत् सम्यक्, परन्तु
That is not the only reason. Sharada Mahodaya vadati समयभेदः अस्ति इति तदपि सम्यक् एव. There is a difference between what apatat signifies and what patitavan signifies, although both are bhutakala. Parantu tasmin विषये इदानीं न प्रविशामः. अन्यः अन्यत् कारणम् अस्ति वा? मध्यमपुरुष प्रथमपुरुष सर्वे पुरुषां we can use patitavan patitavati. Apatat will change depending on purushas. अस्तु, भाषायाः सौलभ्यार्थं वयं एकेन पदेन कालम् अपि च लिङ्गमपि बोधितुं शक्यते. कालं पुस्तकं पठितवान् गोपि अस्ति अत्र. अस्तु, परन्तु वयं बालकः इति पश्यामः चेत् पुल्लिङ्गः इति वयं जानीमः किल. पुस्तकं पठितवान् इति ह्रस्वरूपेण वक्तुं शक्नुमः. अस्तु अस्तु अस्तु. कः अपि पठितवान् इति, किन्तु कोऽपि पुरुषः पठितवान् इति वयं ऊहां कर्तुं शक्नुमः. आम् आम् आम्, सत्यं सत्यम्. अस्तु, शैलजा महोदय, भवती किमपि वक्तुम् इच्छति वा? आम्, अपठत् इति लङ्लकाररूपेण या क्रिया आरब्धा सा क्रिया समाप्ता, किन्तु पठितवान् बालकः इदानीं पश्यामि तादृशमपि वक्तुं शक्नुमः. या क्रिया आरब्धा सा क्रिया पुनः वर्धयितुं शक्नुमः. उत्तमम् उत्तमम्. आम् आम्, तत् सम्यक् एव. इदानीम् अहं वाक्यद्वयं वदामि. यत् वाक्यं भवती उक्तवती तदेव पुनः अहं वदामि. अहं लिखामि अत्र. बालकः पुस्तकं पठितवान्. बालकः पुस्तकं पठितवान्. क्षम्यतां, प्रथमं वयं लङ्लकाररूपं स्वीकुर्मः. बालकः पुस्तकम् अपठत्. तम् अस्तु, अहम् एवं अपठत्. तं बालकं पश्यामि. यथा भवती उक्तवती, बालकः पुस्तकम् अपठत्. एकः बालकः अस्ति, सः भूतकाले भूते काले एकं पुस्तकम् अपठत्. इदानीं तं बालकं पश्यामि. तं बालकं पश्यामि. वाक्यद्वयम् अस्ति. कथम् अहम् एकेन वाक्येन वदामि? पुस्तकं पठितः बालकः अहं पश्यामि. जनेव महोदय, भवान् वदतु. यः बालकः पुस्तकं पठितवान्, यः बालकः पुस्तकम् अपठत् तं अहं पश्यामि. तं बालकम् अथवा तं अहं पश्यामि. उत्तमम्. एकः मार्गः एषः. अपरः मार्गः कथं? पुस्तकं पठितः बालकः अहं पश्यामि. पुस्तकं पठितः बालकः एकनिमिषम्. बालकः पुस्तकं पठितः बालकः अहं पश्यामि. बालकं might has to be balakam, right? पुस्तकं पठितवन्तं बालकं पश्यामि. पुस्तकं पठितवन्तं बालकं पश्यामि. पठितवन्तं बालकं पश्यामि. बालकं किमर्थं पठितवन्तं बालकं पश्यामि? अहं पश्यामि. अहं बालकं पश्यामि.
पठितवन्तं बालकं पश्यामि. कीदृशबालकं? पठितवन्तं बालकं. पठितवन्तं बालकं. अस्तु, उत्तमं. That is द्वितीया विभक्ति चेत् द्वितीया अहं पश्यामि. कस्य द्वितीया विभक्तिः? बालकस्य द्वितीया विभक्तिः. बालकः विशेष्यः, बालकं पश्यामि, विशेषणः अपि द्वितीयविभक्त्याम् एव भवति. पठितवन्तं तदपि विशेषणः अपि विशेषस्य विभक्तिं स्वीकरोति. अस्तु अस्तु, उत्तमम् उत्तमम्. अत्र पठितवान् बालकः अस्ति, पुस्तकं पठितवान् बालकः अस्ति, तं बालकं पश्यामि. अतः अत्र पश्यन्तु, look at how we are framing the sentence now. पुस्तकं अहं पुनः पृथक् पृथक् कृत्वा वाक्यद्वयेन वदामि. पुस्तकं पठितवान् बालकः अस्ति, तं बालकं पश्यामि, तं बालकम् अहं पश्यामि. अत्र पश्यन्तु, this is the actual, अथवा actual इति न वदामि, अत्र भाषायां अन्यथा अपि वयम् उपयोगं कुर्मः, परन्तु as an adjective, क्षेमा महोदय, ध्वनिः आगच्छति, कृपया म्यूट् करोतु. as an adjective, पुस्तकं पठितवान् बालकः. बालकः कीदृशः? पठितवान् बालकः, पुस्तकं पठितवान् बालकः. So the usage of the iktavatu as an adjective is its uniqueness. अत्र अपठत् इति रूपं प्रयोक्तुं न शक्यते. We cannot use the अपठत् रूपं in this sentence. To determine or to भूतकालं दर्शयितुम् अत्र इक्तवतु प्रयोगस्य एव उपयोगं कर्तुं शक्नुमः, यतः एषः विशेषण शब्दः अस्ति. This is a uniqueness of the iktavatu prayoga. This is why there exists this form as compared to this form. Kimartam ityukte, only using this form we can express these kinds of adjectives. भवन्तः एतद् अवगच्छन्ति वा? बहु मुख्यः अंशः. अत्र प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु. अवगच्छति, परन्तु Can you explain again, Haivat Mahoday? So the question is, why are there two forms, apatat, patitavan? Why not just one? Of course, there are some minor differences in the kala bodhanam, tat sarvam, parantu the main reason why this exists, this form exists, is to serve as an adjective. Visheshana Vishesha Bhava. To serve as an adjective to describe something. Pustakam patitavantam balakam pashyami. Here you are using patitavantam to signify the bhutakala. That the balakaha pustakam, he already read the pustakam. This sentence cannot be expressed using apatat. There's no way, because apatat is a verb. Here patitavantam is an adjective. किमर्थं पठितं न आगच्छति तत्र? पुस्तकं पठितं बालकं पश्यामि. तद् अग्रे पश्यामः. पठितं describes the karma, not the subject. परन्तु तद् अग्रे पश्यामः. अहं यः बालकः पुस्तकम् अपठत् तं पश्यामि. Yeah, that's the correct form. I mean, it gives the same meaning, right? It gives the same. यः बालकः पुस्तकम् अपठत् तं
pashyami. Atra. Can be used like that? There that apatat will come. There that will come. Yaha balakah pustakam apatat tam pashyami. Atra yaha tam upayogam karaniyam. Tatra yaha tam satyam upayogam karaniyam. तस्य उपयोगं करणीयम् करणीयं यः सः तादृशः प्रयोगः मास्तु इति चेत् एषः एव केवलः मार्गः. दिस् इस् दि ओन्ली वे. पुस्तकं पठितवन्तं बालकं पश्यामि. सो एक्चुअली विशेषणस्य उपयुज्य कर्तुम् इच्छन्ति चेत् आम् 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 वस्तुतः अत्र बालकः पुस्तकं पठितवान्. The actual order of this would be पुस्तकं पठितवान् बालकः अस्ति. पुस्तकं पठितवान् बालकः अस्ति. अत्र वयं लिखितवन्तः पुस्तकं पठितवान् बालकः अस्ति. पठितवान् इत्युक्ते पठितवान् बालकः इत्युक्ते आङ्ग्लभाषायाम् अहं लिखामि the boy who read the boy who read the book. अस्तु इट् इस् डिफिकल्ट् टु साक्षात् अनुवादं कर्तुं न शक्नुमः. द रेड् द बुक् बाय् इति भवति. Who iti mastu? There that yaha upayogam will come there. The boy who read the book. Yaha balakah pustakam. परन्तु एवं भवति. The read the book boy. आङ्ग्लभाषायाम् एवं वक्तुं न शक्नुमः. Read the book is an adjective of the boy. Boy. Book reading boy. Please. Book read boy. Book reading boy. Then it will become present. Book reading boy. Then present tense ho jayega. एकं वारं पुनः अहं वदामि. अत्र बालकः पुस्तकं पठितवान्. So this sentence सामान्य भाषायां वयं किं वदामः? बालकः पुस्तकं पठितवान्. We translate into English as the boy read the book. Parantu aham vadami, I am saying now that this is actually not the actually technically this is not the translation. The translation for this should really be the viewed in this manner. Patitavan pustakam patitavan balakah asti iti. Pustakam patitavan balakah. So it should be the an adjective describing the boy. Parantu samanya Mohini Mahoday bhavati avagachati va? No, please tell again. Yeah, please explain to me. Like you said, patitavan pustakam patitavan balakah asti, right? That is the original sentence. And then patitavan, as such, when we take, the meaning is the boy who read the book. Is that correct? No, patitavan is read. The patitavan is read boy, the read boy. Pustakam patitavan, read the book boy. It's an adjective of the boy. This is technically how you should think of it, is what I'm saying. Patitavan is read boy. Read boy. Okay. Angla bhashayam tata vaktum na shaknumaha. So it is like the boy who read the book iti chintayamaha. Parantu samanya prayoge, in day-to-day sambhashanam, we tend to associate this meaning with the patitavan. The boy read the book. Instead of saying the read the book boy is there,
Oh, okay, okay. We take it to mean the boy read the book. I'm just We need saying. to add the verb when we actually have to, when we do Patitavan, we have to add another verb so that it makes sense. But we kind of assume it is there in Sanskrit. The verb is assumed to be there. Satyam. Verb is assumed to be there. Thank you. So what I'm saying is, patitavan apicha itopi pratyaha vayam astu itopi pratyane vayam drakshyamah ikta tavatu tavyat tatva tavya katam aniyar शत्र इति अग्रे एव पश्यामः शानच् इतोपि किम् अस्ति अस्तु इतोपि अपि भवति भविष्यत् काल शत्रुरूपाणि सन्ति कर्मणि न ते नास्ति अत्र ये प्रत्ययाः दत्ताः सन्ति ते सर्वे विशेषणाः they are all adjectives. This is the main lesson. Idanim vayam, although we use patitavan as a replacement for apatat, in reality it is an adjective. This is the main point to note from this session. Atra astu vayam tavya aniyar iti sarvam पुनः अग्रे पश्यामः परन्तु अत्र यत् येषु वयं पठितवन्तः तेषु प्रश्नाः सन्ति वा इदानीं अस्तु उत्तमं तर्हि एकनिमिषम् अस्तु अहं किञ्चित् गृहपाठस्य विषये वक्तुम् इच्छामि गृहकार्यं एतस्याः कक्षायाः गृहकार्यं I would not say it is compulsory. परन्तु मुख्यः अंशः अस्ति भवन्तः संस्कृतं शृण्वन्तु इति अत्र भाषायाः वर्धनाय चत्वारः अंशाः सन्ति वयं सर्वे जानीमः श्रवणं वचनं अथवा भाषणं पठनं लेखनं अत्र मुख्यः अंशः अहं चिन्तयामि मम मते मुख्यः अंशः अस्ति श्रवणं संस्कृतस्य श्रवणं गृहकार्ये लेखनं भवति परन्तु अहं गृहकार्येषु एतान् सर्वान् अंशान् आच्छादयितुं प्रयत्नं करोमि. I will try to cover all of these aspects. Atah grihakaryam will not just be here is an exercise, write the answer. Mukhyaha itopi katam bhavati ityukte bhashanam bhavati. We will have speaking exercises. Shravanam bhavati. We will have listening exercises. So I envision most of the exercises will be over the WhatsApp group. Shravanam bhashanam iti WhatsApp madhye vayam kartum shaknumaha. There may be an audio or a video posted. Apicha bhavantaha grihakaryani WhatsApp group madhye punaha आरोपयितुं शक्नुवन्ति.
You can record your audio and place it on the WhatsApp group. तदुपरि पठनार्थं लेखनार्थम् अभ्यासाः भवन्ति, ते निश्चयेन भवन्ति, परन्तु तान् अभ्यासान् वयं गूगल ग्रुप्स अथवा गूगल क्लासरूम मध्ये कुर्मः। परन्तु मुख्यः अंशः, भवतां समयः नास्ति चेत् कृपया श्रवणस्य अपि च भाषणस्य अभ्यासान् निश्चयेन कुर्वन्तु। लेखनस्य पठनस्य वा समयः नास्ति चेत् चिन्तां मा कुर्वन्तु। तदपि कुर्वन्ति चेत् लाभाय भवति, परन्तु चिन्ता नास्ति। समयः यथा ह्रासः तर्हि निश्चयेन श्रवणस्य अभ्यासं प्रथमं कुर्वन्तु, भाषणस्य अभ्यासं द्वितीयं कुर्वन्तु इत्येव अहं वक्तुम् इष्टवान्। अस्तु, पुनः अहं वदामि, our primary means of communication will be the WhatsApp group. So everyone somehow please join the WhatsApp group. इदानीं वयं कक्षां समापयामः, परन्तु इतः परं ये जनाः WhatsApp प्रवेष्टुम् इच्छन्ति ते कृपया प्रतीक्षां कुर्वन्तु। अहं वदामि कथं करणीयम् इति। अस्तु, Sajeev ji, did you have any other admin things to say? No, Mahodaya. Bhavan samyak, you explained it all very well. Yeah. अस्तु अस्तु, तर्हि वयं कक्षां समापयामः। सजीव महोदय, भवान् एव मङ्गलश्लोकं वदति वा? वदामि। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। श्रीगुरुभ्यो नमः। हरिः ॐ। अस्तु, सर्वेभ्यो धन्यवादाः। ये इतोपि प्रश्नान् येषां सन्ति ते कृपया पृच्छन्तु, अथवा अग्रिमे सप्ताहे पुनः मिलामः। धन्यवादाः। एकः प्रश्नः अस्ति महोदय, पृच्छतु। शिक्षा पुस्तकं गूगल ग्रुप मध्ये अस्ति वा? PDF नास्ति। शिक्षा should we order it as a group then, Bhagya, like when if it is available? जालपुटे लभ्यं नास्ति। भगिनी, अहं चैट मध्ये एकं लिंक प्रेषितवती, तत्र लभ्यते। मालती WhatsApp मध्ये नास्ति, अत्र Zoom चैट मध्ये। Zoom लिंक मध्ये, चैट मध्ये। चैट मध्ये। ओके, सॉरी। अहम् एतद् WhatsApp गणे अपि स्थापयामि। ओके, तत्र लभते वा? आं भगिनी, अहं तत्र एव ऑर्डर कृतवती। धन्यवादः। $30 अस्ति वा? अस्तु, अन्ये प्रश्नाः सन्ति वा? मम टेलिफोन् नम्बर् अस्तु, तद् एकनिमिषम्, अहं रेकार्डिङ्ग् स्टाप् करोमि, तदनन्तरम् एतत् कुर्मः। परन्तु अपरे प्रश्नाः सन्ति वा संस्कृतविषये अथवा कक्षायाः विषये? नास्ति चेत् अस्तु, अग्रिमे सप्ताहे मिलामः पुनः। धन्यवादाः। धन्यवादाः। पुनर्मिलामः। क्ता प्रत्ययः इति निश्चयं कृतवती, क्ता प्रत्ययः एव। अस्तु, परन्तु क प्रत्ययः इति कथं रूपं भवति? अन्यः प्रत्ययः अत्र शासितम् इति पदस्य यथा भवान् लिखितवान्, क्ता प्रत्ययः एव समीचीनम्। अस्तु अस्तु, धन्यवादः महोदय। अस्तु।